गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पद आनः शृण्वन्नोतिभिः सीदसादनम् ॐ महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवत्। ॐ वाग्देव्यै नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्वम भवोद्भवाय नमः। वामदेवाय नमः। ज्येष्ठाय नमः। श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः। कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो धघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उदोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैष शिवतमा शिवं बभूवते धनो शिवा शरप्त्यायातपदया नो रुद्रमृडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुभाषन्दमया गिरिशन्ताभिचाकशे। यामिषं गिरिशं दास्ते बिभर्यस्तवे शिवाङ्गिरित्रताङ्गुर्माहि गोसे पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्च वदामसे यथा नः सर्वमिज्जगदयक्ष्मगोऽसुमनः असत्। अभ्यवोचदति भक्ता प्रथमो देव्याभिषग। अहीगच्छ सर्वाञ्जम्भयन् सर्वाच्चयातु धान्य असंव्यस्ताम्र अरुण उत बभ्रस्सु मङ्गला। ये क्षेमागो रुद्र अभितो दीक्ष श्रिताः सहस्रयो वैशाखुम्येण ईमये। असप्यो वसर्पतिनीलग्रीवो विलोहिता उतैनं गोपा अदृशन्नदृशन्नुदाद्य। उतैनं विश्वाभूतानि सदृष्टा मृडयातिना। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदुषे। अथो ये अस्य सत्त्वानोऽन्देभ्यो करन्दमः। प्रमुञ्च धन्वनस्ममुभयोरार्त्नियोर्च। याश्च ते हस्त इषवः पराता भगवो वपान् अवदत्यदनस्त्वगुं सात्राक्षयते शुधे। निषेव्य शल्यानां मुखा शिवो नः सुमना भवान्। विद्यं धनः कवर्धिनो विशल्यो बाणभागोऽत। अनेशन्नस्येषव आभुरस्य निषङ्गते। याते तन्येरुट्टमास्ते बभूवते तनो त्वयास्मान् विश्वधस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाय न तताय धृष्णवे।
उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने परिते धन्वनायेतिरस्मान् वृणक्तु विश्वता अतो ययषधिस्तवारे अस्मन्निदे इदम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनाम्ने दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिशीमते पतीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य एत्यै जगतां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते बद्धीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सामानाय व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषधिमते तस्कराणां पतये नमो नमः वञ्चते परिवञ्चते तायोनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमस्त्रकाव्यभ्यो जिघातुं सत्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमस्त्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आप्यादिनीभ्यो विविद्यन्तेभ्यश्च वो नमो नम उगणाभ्यः स्त्रगो अतेभ्यश्च वो नमो नमो घृत्सेभ्यो घृत्सपतिभ्यश्च वो नमो नमः प्रातेभ्यो म्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेत्रभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमः मृगयभ्यः श्वनिभ्यश्च वो नमो नमः
श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च द्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविट्टाय च नमो मेरुट्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्राय च शेभ्याय च नमः ऊर्म्याय च वत्स्वन्याय च नमः स्रोतस्याय च द्वेप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमः याम्याय च क्षेम्याय च नमः ऊर्ध्वभ्याय खल्याय च नमः श्लोक्याय चावसाम्याय च नमः वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावबिंधते च नमः वर्मिणे च वरोतिने च नमः बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो नन्दुभ्याय च अनन्याय च नमः धृष्णवे च प्रमृषाय च नमः धूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमः तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च सरस्याय च नमो नाब्द्याय च वैशम् कोप्याय च भट्याय च नमः वर्ष्याय च वर्ष्याय च नमः मेघ्याय च विद्युत्याय च नमः ईत्र्याय च तप्त्याय च नमः वात्याय च रेक्ष्ण्याय च नमः वास्तम्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च रुडाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्त्रे चानीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तेत्याय च कोल्याय च नमः पाद्याय च वाद्याय च नमः प्रतरणाय चोत्तरणाय च नमः आताद्याय च लाप्याय च नमः षष्ट्याय च भेन्याय च नमः सिकत्याय च प्रभात्याय च नमः हिरण्याय च प्रभत्याय च नमः किगोशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः गोष्ट्याय च कृत्याय च नमः तल्प्याय च गेक्याय च नमः काट्याय च गक्वरेट्टाय च नमः हृदयाय च निवेष्ट्याय च नमः पागंसप्याय च रजस्याय च नमः शुष्क्याय च रित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सौर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमाणाय च विघ्नते च नमः आक्तिधते च प्रक्तिधते च नमः वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचन्भत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीभत्केभ्यः
द्रापे अन्धसस्पते दरिद्रन् नीललोहिताम् येषाम् पुरुषाणाम् येषाम् पशूनाम् मा भेर्मा रोमो येषाम् किञ्चनाममद या ते रुद्रशिवा तनोः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागो रुद्राय तपसे कभर्दिनी क्षयद्वीराय प्रभरामये मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पुष्टङ्ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनोमयस्कृधे क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुरायजे पिता तदश्याम तव रुद्रः प्रणीत मानो मान्दमुतमानो अर्भकम् मान उक्ष्यम् तमुतमान उक्षितम् मानो वदे पितरम् मोतमातरम् प्रियामानस्तनुवो रुद्ररेरिष मानस्तोके तनये मान आयुषि मानो गोषमानो अश्वेषुरीरिष वीरान्मानो रुद्रभामितो वदीर् अविश्वम् तो नमसा विधेमते आराप्ते गोघ्नमुदपोरुषज्ञे क्षयद्वीराय संनमस्मेते अस्तु रक्षा च नो अधिज देव प्रोक्यता च न षण्मयच्चद्विबर्हाः स्तयश्रुतम् गत्तसतम् युवानम् मृगन्न भीममुपात्नुमुग्रम् मृडाचरित्रे रुद्रस्तवो नो अन्यम् ते अस्मन्निव बन्तु सेना परिणो रुद्रस्य एतर्वृणक्तपरि त्वेषस्य दुर्मतिरघायो अवस्थिरामघवद्भ्यस्तनश्वमेत्वः स्तोकाय तनयाय मृडयान् मीरुट्टमशिवतम शिवो न सुमना भवान् परमे वृक्ष आयुधन्निदाय कृत्तिम् वसाद आचरपिनाकम् बिभ्रदागये विकिरितविलोयित नमस्ते अस्तु भगवान् यास्ते सहस्रगो एतयोऽन्यमस्मन् निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव एतया तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्र अधिभूम्या तेषागम् सहस्रयो जनेव धन्वानि तन्वसे अस्मिन्महत्यन्नवेऽन्तरिक्षे भवादे नीलग्रीवाश्चितिकण्ठा शर्वादः क्षमाचराः नीलग्रीवाश्चितिकण्ठादिवगो रुद्र उपश्रिताः ये वृक्षेषु सस्मिञ्जना नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्धिना ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम्बतिरक्षय ऐलवृदा ये तीर्थानि प्रचरन्ति श्रिकावन्तानि शङ्गिणा य एतावन्तश्च भूयागुंसश्च दिश रुद्रावितस्थिरे तेषाम् सात्रयो जनेव धन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या ये अन्तरिक्षे ये दिवि येषामन्नं वात वर्षमिषभस्तेभ्यो दश प्राचेत् दश दक्षिणा दश प्रतेचेत् दशोरेचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्दते यम् भीष्मायश्च नो द्वेष्टितं वो जम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुयवोषधे च यो रुद्रो विश्व भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टयश्विषः सुधन्वाय विश्वस्य क्षयति भेषजस्य यक्ष्वामहेशो मनसाय रुद्र नमोभिर्देवमसुरं दवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरा अयं मे विश्वभेषजोऽयं शिवाभिमर्चना ये ते सहस्रमयुतं वाचामृत्योमर्त्यायां तवे तान्यज्ञस्य मायया सत्त्वानव यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युन्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तक तेनान्नेन आप्यायस्व सदाशिव ॐ अग्नाविष्णो सजोषसे मा वर्धन्तु वाङ्गिरः वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवच्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुच्च मे चित्तञ्च आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च ओजश्च मे सहच्च आयच्च मे जरा च आत्मा च मे तनोश्च मे षण्म च मे वन्म च मेऽङ्गानि च मे स्थानि च मे परोगुंषि च मे शरीराणि च मे ज्येष्ठञ्च आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मच्च मे वच्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भस्मा च मे द्राघुया च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वशश्च मे तिशिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुखञ्च मे सुपदञ्च मरुद्धञ्च मरुद्धिश्च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे वयश्च मे प्रियञ्च मे नु कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च श्रेयश्च मे वत्स्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सोच्च मे प्रसोच्च मे शैरञ्च मे लयश्च मरुतञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुच्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ऊर्च मे संवृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे शक्तिश्च मे सपेतिश्च मे कृशिश्च मे वृष्टिश्च मे जैत्रञ्च आद्भिद्यञ्च मे रयश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कूयवाच्च मे नञ्च मे क्षुच्च मे व्रीहेच्च मे यवाच्च मे माशाच्च मे तिलाच्च मे मुद्गाच्च मे खल्वाच्च मे गोधूमाच्च मे मसुराच्च मे प्रियङ्गवच्च मे डवच्च मे श्यामाकाच्च मे नीवाराच्च मे
అశ్మాచ మే మృత్తికాచ మే గిరయచ్చ మే పర్వతాచ్చ మే సికతాచ్చ మే వనస్పతయచ్చ మే హిరణ్యంచ మే యచ్చ మే శ్రీసంచ మే త్రపశ్చ మే శ్యామంచ మే లోహంచ మే అగ్నిశ్చ ఆపచ్చ మే वीरुधश्च म औषधयच्च मे कृष्टपच्यञ्च मे कृष्टपच्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगोषश्च मे रश्मिश्च मे धाभ्यश्च मेऽधिपतिश्च म उपागोषश्च मे पर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आक्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुदग्राश्च मे दिग्राख्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे मायेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे युग्मश्च मे भरेश्च मे वेधिश्च मे धिष्णियाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरभश्च म उपरभाश्च मे धिषवने च मे द्रोणकलशश्च मे वायुव्यानि च मे पूतभृच्च म आधवनीयश्च म आग्नेत्रञ्च मे अभिर्दानञ्च मे ग्राश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे वक्त्रधश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सोत्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरेरङ्गुलय दिशश्च मे यज्ञेन कल्पन्ताम् स्वामश्च मे सोमश्च मे दीक्षा च मे तपश्च म ऋतुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रतान्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रविश्च मे त्रवे च मे दित्यवाच्च मे दित्यौये च मे पञ्चाविश्च मे पञ्चावे च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौये च मे भट्टवाच्च मे भट्टौये च म उक्षा च मे वशा च म ऋषभश्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम पानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताग श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे षष्टौ च मे
द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मेष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मेष्टाचत्वारिंशच्च मे द्वादश्च प्रसवश्च बीजश्च क्रतुश्च शुभश्च मूर्धा च चान्द्यायनश्चान्दश्च भुवनश्च भुवन चाधिपतिश्च ॐ इडा देवार्मनुर्यज्ञनेर्बृहस्पतिरुक्तामदानिशगुं दिशद् विश्वे देवाः सोक्तवाच पृथिवीमा तन्मामायगोऽसीत् मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीम् देवेभ्यो वाचमुद्यासगो सृष्टोषेण्याम् मनुष्येभ्यस्तम् देवा अवन्द ॐ शान्ति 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 हरिः ॐ ध्यायेन्नित्यं महेशम् रजतगिरिनिभं चारुचन्द्रावतंसम् रत्नाकल्पोज्ज्वलाङ्गम्बरशमृगवर भीतिहस्तं प्रसन्नम् पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्यं वसानम् विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् वन्दे देवमुमापतिं सुरगुरुं वन्दे जगत्कारणम् वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्गवन्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि स्थिरस्थाणुप्रभुर्भीमा प्रवरो वरदो वर सर्वात्मा सर्वविख्याता सर्वः सर्वकरो भवः जटी जन्मे शिखण्डे च सर्वाङ्गः सर्वभावना हरश्चारिणाक्षश्च सर्वभूतहर प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवा श्मशानवासी भगवान् खचरो गोचरोऽर्दन अभिवाद्यो महाकर्म तपस्वी भूतभावन उन्मत्तवेष प्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो मायशः महात्मा सर्वभूतात्मा विश्वरूपो मानुः लोकपालोऽन्तरहितात्मा प्रसादाय कर्तभिः पवित्रं च मांश्चैव नियमो नियमाश्रिता सर्वकर्मा स्वयंभूता आदिरादिकरो निधि सहस्राक्षो विशालाक्ष सोमो नक्षत्रसाधकः चन्द्रः सूर्यः शनिश्चेतर्ग्रहो ग्रहपतिर्वर अत्रिरत्या नमस्कर्त मृगपाणर्पणो नघः महातपा घोरतप अदीनो दीनसाधक संवत्सरकरो मन्त्र प्रमाणं परमं तप योगी योज्योमा बीजो महारेता महाबल सुवर्णरेता सर्वज्ञ सुबीजो बीजवानः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापति विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपति काम एव च मन्त्रवित् परमो मन्त्र सर्वभावकरो हरः कमण्डलुधरो धन्वी बाणास्तः कपालवान् अशनीशतघ्नी खड्गी पट्टिशीजायुधीमान् स्रुवहस्तः स्वरूपश्च तेजस्तेजस्करो निधि
उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च ऋकेशश्च सुतीर्थः कृष्ण एव च शृगालरोपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धतारेकपद्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्तडः त्रिजटी चीरवासाश्च रुद्रः सेनापतिर्विभो अहश्चरो नक्तञ्जर स्तिग्ममन्युः सुवर्चसः गजः दैत्याकालो लोकधाता गुणाकर सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतः कालयोगी महानाद सर्वकामश्चतुष्पथ निशाचरप्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरा स्वर्गानुरमितो गति नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो मातपापाशो नित्यो गिरिरो नभः सहस्रास्तो विजयो व्यवसायो यतन्द्रितः अधर्षणो दर्शनात्मा यज्ञकामनाशका दक्षयागापारी च सुसो मध्यमस्तथा तेजोपारी बला मुदितोऽर्थोजितो वरा गंभीर घोषो गंभीरो गंभीर बलवाहनः निक्रोधरूपो निक्रोधो वृक्षकर्णस्थितिर्विभो सुतीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञ संयुगापीडवान तीक्ष्णतापश्चर्यश्व सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञ समुद्रो वडवामुका हुताशन सहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेज जन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखे मुण्डे जटे ज्वाले मूर्तिजो मूर्धगो बले वेणवे पणवी ताली खली कालकटङ्कटः नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहु विभागः सर्वगोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवा मेढ्रजो बलचारी च महीचारे श्रुतस्तथा सर्वतोर्यनिनादी च सर्वतोऽद्यपरिग्रह व्यालरूपो गुहावासी गोमाली तरङ्गवित् त्रिदशस्त्रिकालधृक्कर्म सर्वबन्धविमोचन बन्धनस्त्वसुरेन्द्राणां युधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासाः सर्वसाधुनिषेविता प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञविभागवित् सर्ववासः सर्वचारी दुर्वासा वासवोमरा हैमो ये मकरो यज्ञ सर्वधारीधरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदा संग्रहो निग्रह कर्ता सर्पचीरनिवासनः मुख्यो मुख्यश्च देहश्च कालिः सर्वकामदा सर्वकालप्रसादश्च सुबलो बलरूपधृक् सर्वकामवरश्चैव सर्वदः सर्वतोमुखा आकाशनिर्विरूपश्च निपातो यवयक्कगः रौद्ररूपोऽंशुरादित्यो बहुरश्मिः सुवक्षसि बहुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरो करः मुनिरात्मनिरालोक संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्बति उन्मादो मदनः कामो यश्वत्तोत्तकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी मार्ष्टिश्च सिद्धार्थः सिद्धसाधकः
भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्यय महासेनो विशाखश्च षष्टिभागो गवाम्बतिः वज्रास्तश्च विष्कम्भी चमोस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी चारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्तो निमित्तञ्च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धन भगारिणि अन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्ग चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलात् इतिहासः सकल्पश्च गौतमोऽथ निशाकरः दम्भोऽख्यदम्भो वै दम्भो वश्यो वशकरः कली लोककर्ता पशुपतिर्महाकर्तायनौषधः अक्षरं परमं ब्रह्म बलवच्चक्र एव च नीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः स्वस्वप्नो दर्पणो तत्त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी घोरो वशीकर अग्निज्वालो महाज्वालो अतिधूम्रोहुतोऽभिः वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतना नीलस्तताङ्गुलुब्धश्च शोभनो निरवग्रहः स्वस्तिदः स्वस्ति भागश्च भागी भागकरो लघु उत्सङ्गश्च माङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेयिन महापादो महास्तो महाकायो महायशः महामूर्धा महामात्रो निशालय महान्तको महाकर्णो महोष्टश्च महानो महानासो महाकम्बुर्महाग्रीवश्मशानभाक् महावक्षामोरस्को यन्तरात्मा मृगालय लम्बनो लम्बितोष्टश्च महामायप्पयोनिधि महादन्तो महादंष्टो महाजिह्वो महामुखः महानखो महारोम महाकोशो महाजट प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनि वृक्षाकारो वृक्षकेतु अनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशेषः सामास्य ऋक्सहस्रामिते क्षणः यजुःपादभुजो गुह्य प्रकाशो जङ्गमस्तथा अमोघार्थप्रसादश्च अभिगम्यः सुदर्शनः उपकारप्रियः सर्वः कनकः काञ्चनच्छवी नाभिन्नन्दिकरो भावः पुष्करस्तपति स्थिरः द्वादशस्त्राशनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तङ्कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवानसारथि भस्मजयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजिता शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थो क्रियावस्तो विश्वकर्ममतिर्वरः विशालशाकस्ताम्रोष्ठो यम्बुजालः सुनिश्चलः कपिलः कपिशः शुक्ल आयुश्चैव परोपरः गन्धर्वो यदितिस्तार्क्षः सुविज्ञेयः सुशारदः परश्वधायुधो देवो
अनुकारी सुबान्धव तुम्बवीडो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादोय निन्दिता सर्वांगरूपो मायावी सुहृदोय निलोनलः बन्धनो बन्धकर्ता च सुबन्धन विमोचन स्वयज्ञारिः सकामारि महादंष्ट्रो महायुधः बहुधा निन्दितः शर्वा शङ्करः शङ्करोधन अमरेशो महादेवो विश्वदेवः सुरारिः अयुर्पुत्न्यो निलाभश्च चेकितानो अविस्तत अजैकपाचकापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेत स्कन्दो वैश्रवणस्तत धाता चक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायु अर्यमा सविता रवि उषङ्गश्च विधाता च मान्धाता भूतभावनः विभुर्वर्णविभावी च सर्वकामगुणावा पद्मनाभो मागर्भः चन्द्रवक्त्रो निलोनलः बलवांश्चोपशाम्दश्च पुराणपुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां वति देवदेवः सुखासक्ता सदसत्सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंश्रया कूलहारे कूलकर्ता विद्यो बहुप्रसदा मणिजो वर्धके वृक्षो बकुलश्चन्दनश्चदा सारग्रीवो माजतृ अलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थ छन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्काल स्थानो लोकयितस्तरो सारंगो नवचक्रांगा केतुमाली स्वभावनः भूतालयो भूतपति अहोरात्रमनिन्दिता वायिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयुतो यश्व भोजन प्राणधारणा धृतिमान् मतिमां दक्ष सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्राम गोचर्मवसनो हरि हिरण्यबाहुश्च तथा गुहापालप्रवेशिनां प्रकृष्टारिन्माहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः महागीतो महानृत्यो यप्सरो गणसेविता महाकेतुर्महाधातु अनैकसानुचरश्चलः आवेदनीय आदेश सर्वगन्धसुखावा तोरणस्तारणो वात परिधीपतिकेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिका नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वण आषाढश्च सुषाढश्च ध्रुवोतारिणो हरः वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापतः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो असमाम्नाय तीर्थदेवो मारतः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नप्रभूतो रत्नांगो महार्णवनिपानवित् मूलं विशालोऽज्ञमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोऽधिरोहश्च शीलधारी महायशः सेनाकल्पो महाकल्पो योगो युगकरो हरि युगरूपो महारूपो महानागानो वधः न्यायनिर्वपणपादा पंडितोऽयचलोपमा बहुमालो महामाल शशिहरसुलोचनः
విస్తారో లవణకోపః స్త్రియుగः సఫలోదయ త్రిలోచనో విషణ్ణాంగో మణివిద్ధో జటాధరః బిందర్విసర్గः సుముఖాం శరः సర్వాయుధः స నివేదనः సుఖాజాతా సుగంధారో మాధనో గంధపాలే చ భగవాన్ ఉత్తానः సర్వకర్మణాం మంథానో బహుళో వాయు సకలः సర్వలోచనః తలస్తాళకరస్తాళి ఊర్ధ్వసంవననో మాన్ ఛత్రం సుఛత్రో విఖ్యాతో లోకः సర్వాశ్రయక్రమః ముండో విరూపో వికృతో దండీ కుండీ వికుర్వణ హర్యక్షకుభో వజ్రీ శతజిహ్వः సహస్రపాత్ సహస్రమూర్ధా దేవేంద్ర సర్వదేవమయో గురు సహస్రబాహుః సర్వాంగ శరణ్యः సర్వలోకకృత్ పవిత్రం త్రికకున్మంత్ర కనిష్ట కృష్ణ పింగళ బ్రహ్మదండ వినిర్మాత శతగ్నిపాశశక్తిమాన్ పద్మగర్భో మహాగర్భో బ్రహ్మగర్భో జలోద్భవ గభస్తిర్బ్రహ్మకృద్బ్రహ్మి బ్రహ్మవిద్ బ్రాహ్మణో గతి అనంతరూపోనైకాత్మ తిక్మతేజా స్వయంభువ ఊర్ధ్వగాత్మ పశుపతిర్వాతరం మనోజవ చందనీ పద్మనాళాగ్ర సురభ్యుప్తరణో నర కర్ణికారమా స్వగ్రీ నీలమౌలిః పినాకధృత్ ఉమాపతిరుమాకాంతో జాహ్నవీ భృగుమాధవ వరో వరాహో వరదో వరేణ్యः సుమహాస్వనః మహాప్రసాదో దమన శత్రు శ్వేతపింగళ పీతాత్మా పరమాత్మా చ ప్రయతాత్మా ప్రధానధృత్ సర్వపార్శ్వముఖస్త్రక్ష ధర్మసాధారణో వర చరాచరాత్మా సూక్ష్మాత్మా అమృతో గో వృషేశ్వర సాధ్యర్షిర్వసురాదిత్యో వివస్వాన్ సవితామృత వ్యాసः సర్గः సుసంక్షేపో విస్తర పర్యయో నరః ఋతుః సంవత్సరో మాసః పక్షः సంఖ్యా సమాపనః కళాకాష్టాలవామాత్ర ముహూర్తాః క్షపాక్షణాః విశ్వక్షేత్రం ప్రజాబీజం లింగమాద్యస్తు నిర్గమః సదసద్వ్యక్తమవ్యక్తం పితామాతా పితామహः స్వర్గద్వారం ప్రజాద్వారం మోక్షద్వారం త్రివిష్టపం నిర్వాణం లాదనశ్చైవ బ్రహ్మలోకః పరాగతిః దేవాసుర వినిర్మాత దేవాసుర పరాయణ దేవాసుర గురుర్దేవో దేవాసుర నమస్కృతః దేవాసుర మహామాత్రో దేవాసుర గణాశ్రయ దేవాసుర గణాధ్యక్షో దేవాసుర గణాగ్రణీః దేవాతిదేవో దేవర్షిర్ దేవాసుర వరప్రదః దేవాసురేశ్వరో విశ్వో దేవాసుర మహేశ్వరః సర్వదేవమయో చింత్యో దేవతాత్మాత్మసంభవ ఉద్భిక్త్రివిక్రమో వైద్యో విరజో నీరజో వరః ఈడ్యో అస్తీశ్వరో వ్యాఘ్రో దేవసింహో నరర్షభః విబుధోగ్రవరः సూక్ష్మ సర్వదేవస్తపోమయః సుయుక్తః శోభనో వజ్రీ ప్రాసానాం ప్రభవోऽవ్యయః గుహః కాందో నిజः సర్గः పవిత్రం సర్వపావనః శృంగే శృంగప్రియో బభ్రో రాజరాజో నిరామయ అభిరామः సురగణో విరామः సర్వసాధనః లలాటాక్షో విశ్వదేవో హరిణో బ్రహ్మవర్చసః స్థావరాణాం పతిశ్చైవ నియమేంద్రియవర్ధనః సిద్ధార్థः సిద్ధభూతార్థో అచింత్యः సత్యవ్రతः శుచిః ప్రతాదిపః పరం బ్రహ్మ భక్తానాం పరమాగతిః విముక్తో ముక్తతేజాశ్చ శ్రీమాన్ శ్రీవర్ధనో జగత్ శ్రీమాన్ శ్రీవర్ధనో జగత్
ब्रह्ममुरारिसुरार्चितलिङ्गम् निर्मलभाषित शोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् देवमुनिप्रवरार्चितलिङ्गम् कामदान करुणाकरलिङ्गम् रावणदर्पविनाशकलिङ्गम् तर्पणमामि सदा शिवलिङ्गम् सर्वसुगन्धि सुलेपितलिङ्गम् बुद्धिविवर्धन कारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् कनकमहामणि भूषितलिङ्गम् फणिपतिवेष्टित शोभितलिङ्गम् दक्षसुयज्ञ विनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दन लेपितलिङ्गम् पङ्कजहार सुशोभितलिङ्गम् सञ्चितपापविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् देवगणार्चित सेवितलिङ्गम् भावैर्भक्तिभिरेव च लिङ्गम् दिनकरकोटि प्रभाकरलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गम् सर्वसमोद्भव कारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवर पूजितलिङ्गम् सुरवनपुष्प सदार्चितलिङ्गम् परात्परम् परमात्मकलिङ्गम् तत्प्रणमामि
पृथिवी सस्यशालिनी ब्राह्मण संकृष्टया स्वस्तिर्भवतु सर्वेषां शान्तिर्भवतु सर्वेषां कुशलं भवतु सर्वेषां मङ्गलं भवतु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखं भवेत् ततो सुखप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परस्तमहेश्वरः पार्वतीपतये हर महादेव सद्गुरुनाथ महाराज की जय गोविंद